सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमेवावशिष्यते। शांति शांति शांति। सातवां यस्मिन् सर्वाणि भूतान्यात्मैव भूद्विजानतः तत्र को मोहः कस्योक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमघायमव्रणमस्नाभिरगुं शुद्धमपापविद्धम् कविर्मनीषी बलिभो स्वयंभूर्याथातथ्यतोऽर्थान् व्यदधाच्छाश्वती समाभ्यः अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इमते तमो यगुविद्यायागुम्रता अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीरानायेनस्तद्विचक्षिरे विद्याञ्च विद्याञ्च यस्तद्वेदो भयगुंसः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इमते तमो यगुसम्भूत्यागुं रताः। हरिः स्तोतुं प्रवृत्ता यदनवधि महानन्दमालक्ष्य दूरात् प्रत्यावर्तन्त सर्गस्थितिलयमखिलस्यास्य येनामनन्ति स्थाने विवेक्षरे यो वसति सततं नित्यमुक्तानुशक्तः सोऽयं कृष्णः कृपालुः स्वयमवति निजान् स्वामिनारायणो नः। विश्वात्मानमनन्तं व्याकृतदेवादिविविधभेदं तं कल्याणगुणनिकेतं कृष्णं वन्देऽक्षराक्षरातीतम् सरोजये सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामहमधुना तनोमि विवृतिं सुबोधिनीं सरला सजयति विश्वव्यापी कर्म
धर्मभिरखिलैः समाराध्यः अनवद्यमङ्गलगुणे विचित्रशक्तिश्रुतश्रुतिषु असौ यः पुरुषः पूषा येन व्याप्तमिदं जगत् स ईशः सत्यधर्मेकदृष्टये नस्तमोह्यात्। विघ्न विघाताय सुबोधिनी नामक विवृतेः आदौ साक्षात् सहजानन्दस्य शिष्यः अयं योगिराट् गोपालानन्दस्वामिवर्यः मङ्गलाचरणं करोति। मम पापं गलयति नाशयति इति मङ्गलम्। विघ्नानां हरणं। कदाचित् श्रुतिव्याख्यानम् उपनिषद्व्याख्यानम्, अतः उपनिषत्सु भगवता अपि अभिप्रेतम् अर्थतत्त्वं स्वप्रतिभायां नायाति, तदानीमेव खलु व्याख्यानं कर्तुं शक्नोति। अतः यस्य परमपुरुषस्य व्याख्यानं कर्तव्यं, निरूपणं कर्तव्यं, तस्यैव चरणनलिनयोः सन्निधौ प्रार्थनां करोति। कथमपि मदीयं कार्यम् इदं सुबोधिनी व्याख्यानकरणरूपं कार्यं पूर्णताम् इयात्। अतः तमेव शरणवरणं कृत्वा प्रार्थनां करोति। प्रार्थनासमये एव ये प्रार्थनां कुर्वन्ति तेषां मनसि विश्वासः अपि समायाति। कदाचित् विश्वासो न समायाति, तदानीं विघ्नाः अधिकाः स्युः। अतः मङ्गलमपि अधिकं कर्तव्यम् इत्येवं रूपेण प्रार्थनामपि अधिकादधिकतरं कुर्वन्ति। अत एव पूर्वं एते पूर्वजाः सत्सम्प्रदाये विद्यमानाः सर्वेपि निर्णयमपि अकुर्वन्। विघ्ननाशार्थं विघ्नसमसङ्ख्याकमङ्गलम् अपेक्षितम्। यावान् विघ्नः तावती प्रार्थना अपेक्षिता खलु। तत् कथं ज्ञायते? ज्ञायते इति तु न। यदि स्वतः ते एव स्वमनसा चित्तेन चिन्तयन्ति तर्हि तत् मनसि समायाति। तदानीं तु एकेन मङ्गलेन नालम् इतोपि मङ्गलाचरणं कुर्मः, इतोपि तस्य सन्निधौ प्रार्थनां कुर्मः इत्येवं रूपेण विचिन्त्य ते एव स्वतः कुर्वन्ति। कदाचित् विघ्नः अल्पः भवति चेत् क्लेशो नास्ति। विघ्नः अधिकः अस्ति चेत् कृतेन मङ्गलेन नाशोपि न स्यात्। परन्तु मङ्गलाचरणमित्याकारकं तु केवलं चित्तवृत्तिभावविशेषः सः। लेखने वा वचने वा नायाति। यद् प्रार्थना वर्तते सा हार्देन भावेन भवेत्। कदाचित् हार्दभावः अपि पूर्णता न गच्छति चेत् इतोपि मङ्गलद्वयं श्लोकद्वयं श्लोकत्रयं स्तोत्रद्वयं स्तोत्रचतुष्टयम् एवं रूपेण अपि कर्तव्यं भवति। अन्यथा कदाचित् ग्रन्थ आरचनमध्ये एव प्रतिबन्धो भवति, बहुदिनपर्यन्तम् अग्रे एव न गच्छति। तदानीं पुनरपि पूजादिकं विधाय मङ्गलाचरणं कृत्वा पुनः अनुवर्तयति, तदानीं पूर्णतां गच्छति। अध्ययनमपि एवमेव। आरम्भः अभवत्, मध्ये विघ्नः समागतः, दीर्घविघ्नः भवत्येव न। पुनरपि भगवन्तं सम्प्रार्थ्य प्रार्थनादिकं कृत्वा पुनरपि आरभामहे, कदाचित् पूर्णतां गच्छेत्।
विघ्नः तु अस्ति इति तु वयमपि जानीमः। यतोहि अस्माकं बुद्धिप्रतिभया एव तत् अस्मद्बुद्धौ आरूढं भवेत्। अस्मद्बुद्धिप्रतिभायामेव क्लेशो अस्ति चेत् तदानीमपि आरूढं न भवति। बहिर्विद्यमान अनेकविघ्नादिकं भवति। तत्र गच्छतु अत्र गच्छतु, कार्यक्रमः अस्ति, अद्य मास्तु श्वः मास्तु इत्यादि रूपेणापि भवति। वेदनादिकमपि आयाति, दन्तबाधा, उदरबाधा इत्यादि रूपेण, ज्वरः, एक्सिडेण्ट् इत्यादि सर्वमपि आयाति। अतः वारं वारं मङ्गलाचरणं कर्तव्यम्। अत एव यस्य ग्रन्थस्य अध्ययनार्थम् आरम्भो भवति तस्य ग्रन्थस्य मूलस्य पारायणेन सहैव प्रत्यहं प्रार्थनां कुर्वन्तः अध्ययनस्य आरम्भं कुर्मः। अध्ययनम् इत्याकारकं तु आरभ्यमाणमेव कार्यं, तत् पूर्णं तु कदापि न भवति। जिंदगी भर भणવું જોઈએ એવું જ કહે છે ને। जीवनपूर्णम् अध्ययनमेव, तस्य आरम्भः एव प्रत्यहम्। अतः प्रत्यहं मङ्गलाचरणं कर्तव्यं। ग्रन्थकर्त्रा यन् मङ्गलाचरणं कृतं तत् अविस्मृत्य प्रत्यहम् अस्माभिः पारायणरूपेण कर्तव्यं। येन पारायणेन अस्माकम् अध्ययनसम्बन्धिविघ्नाः अपि विनष्टाः भवन्ति, तस्य अनुग्रहो भवति। न्यूनान्यूनम् एतन् मङ्गलाचरण श्लोके यद् अर्थतत्त्वादिकम् उपपादितं तन् मनसि वारं वारं समायाति। न केवलं तावदेव, अस्माभिरपि अग्रे कदाचित् किमपि कार्यादिकम् आरब्धव्यं, तदानीम् अस्माभिरपि सर्वेष्वपि कार्येषु मङ्गलाचरणं, भगवत्प्रार्थना विधेया इत्याकारिका शिक्षा अपि प्राप्ता भवति। येषाम् एतादृशं परम्परागतम् अध्ययनं ते एव वारं वारं यत्किमपि कार्यम् आरम्भं कुर्वन्ति। पहले चलो भूमि पूजन કરી નાખવાનું છે, કરવાનું છે। पहले चलो, पहले भगवान का प्रार्थना करना है, एक स्तंभ निकाल के यज्ञशाला निर्माण करना है, विजय ध्वजन निर्माण करो। ये कैसे आया? परंपरा से आया, शिष्य शिक्षा से आया। अस्मद्गुरु गुरुभिः यज्ञशालादिकं निर्मापितं, तैः ध्वजादिकं निर्मितम्, आदौ पूजादिकं विहितम्। अतः अस्माभिरपि यज्ञशालादिनिर्माणावसरे भूमिपूजादिकं कर्तव्यं। गरुडध्वजादिकं निर्माय तत्पूजनादिकं कृत्वा तद्वारा एव कर्तव्यम्। अन्ततो गत्वा कार्यपूर्त्यनन्तरं गरुडध्वजस्य अवरोहणमपि कर्तव्यम्। आरोहणम् अवरोहणं सर्वमपि जानीमः, अतः कुर्मः। अतः निर्विघ्नं तत् कार्यं पूर्णमपि भवति। अन्यथा विघ्नैः पुनः पुनः प्रतिहन्यमानाः एवमेव भवति। अतः आरब्धं कार्यं पूर्णमेव न गच्छति। अतः एतादृशी शिक्षा अपि अस्माभिः प्राप्ता भवति। तत् केन कारणेन आगतमिति चेत् तैः मङ्गलाचरणं तु कृतं मङ्गलाचरणं ग्रन्थस्य आदौ निबन्धनं कृतम्। अतः अस्माभिः अस्मत्कृते एतादृशी शिक्षा प्राप्ता। अतः मङ्गलाचरणस्यापि फलं वर्तते ग्रन्थसमाप्तिः। कृतस्य मङ्गलस्य रेखोपरेखा विन्यासेन लेखनं यत् कृतं तस्य किं फलमिति चेत् शिष्यशिक्षा। अतः पूर्वजानां यस्मिन् कस्मिन्नपि कार्ये सर्वत्रापि फलं तु अस्ति एव। विना फलं किमपि कार्यं प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते। एतादृशाः वेत्तारः पूर्वजाः कथं वा किमपि कार्यम् एतादृशं फलमनुद्दिश्य कुर्युः। अतः एतत् कार्यं सर्वमपि मङ्गलाचरणादिकं प्रार्थनादिकं किमपि निष्फलं तु नास्त्येव। कारणमस्ति चेत् कार्यः भवत्येव। कारणं मङ्गलाचरणमस्ति चेत् समाप्तिः भवत्येव।
अतः कार्यकारणबद्धमेव इदं निखिलमपि सत्सम्प्रदाये विद्यमानं। यतोहि एते शिष्टाः पूर्वजाः। शिष्टाः इति चेत् किं? शिष्टः नाम फलसाधनतांशे भ्रान्तिरहितः। अस्य कार्यस्य अस्य फलस्य कृते इदं साधनं भवति, कारणं भवति इत्येतस्मिन् विषये येषां भ्रान्तिरेव नास्ति, निश्चयात्मिका बुद्धिः वर्तते, ते शिष्टाः। अतः शिष्टानां पूर्वजानां फलता साधनतांशे भ्रान्तिरहितानाम् आचरणे मङ्गलाचरणं वर्तते। अतः तत् निष्फलं तु भवत्येव न कथमपि। अतः मङ्गलमस्ति चेत् समाप्तिर्भवत्येव, मङ्गलं नास्ति चेत् कथमपि समाप्तिः न भवति। तर्हि मङ्गलाचरणं कृतं चेत् समाप्तिर्भवत्येव। कुत्रचित् बन्धितं खलु इति चेत् यावत् सङ्ख्याकं मङ्गलाचरणम् अपेक्षितम् आसीत् तावत् न कृतं स्यात्, अतः पूर्णं नाभूत्। यतोहि विघ्नाः व्यक्तिशः भिन्नभिन्नः भवति, स्थानादपि भिन्नभिन्नो भवति। तत्तादृशं स्थानं भवति, तत्र गत्वा कर्तव्यं चेत् तत्र अस्माभिः अधिकादधिकं मङ्गलं कर्तव्यम्। अस्यैव ग्रन्थस्य अध्ययनार्थं कालुपुर् मार्केट् मध्ये स्थापयामः तर्हि प्रत्यहं पूर्णं मङ्गलाचरणमेव कर्तव्यम्, अध्ययनं तु न भवत्येव। तदेव अत्र कुर्मः तर्हि दिनं प्रति एकवारं मङ्गलाचरणं कुर्मः चेदपि भवति। अतः अध्ययनार्थं योग्यस्थानमस्ति खलु, तदाधारेणापि मङ्गलाचरणस्य विषये व्यत्ययः भवत्येव। अतः समसङ्ख्याकमङ्गलमपेक्षितं। यत्र क्वापि मङ्गलाचरणसमाप्तिरभूत्, मङ्गलाचरणमेव नास्ति खलु चेत् तत्र तेन कदाचित् पूर्वे जन्मनि ततः पूर्वे जन्मनि मङ्गलाचरणं कृतं स्यात्। यतोहि आत्मा तु नित्यः, इदं शरीरमिदानीं प्राप्तम्। अतः आत्मगतगुणविशेषेण तत्कार्यं भवति। यतोहि कारणमस्ति चेत् कार्यं तु भवत्येव। अतः कार्यकारणयोः द्वयोः अन्वयव्यतिरेकाभ्याम् इदं निश्चीयते, एतेनैव कार्यं भवति इति। अतः मङ्गलाचरणं तु अपेक्षितं, तत् समसङ्ख्याकमपि अपेक्षितम्। अतः गोपालानन्दस्वामिभिः स्वतः चिन्तितम्, एकेन मङ्गलाचरणेन इदं तु पूर्णं न भवति। अतः पुनरपि एकवारं प्रार्थना विधेया। यतोहि तद् हृद्गतभावः एतस्मिन् अवतरितः भवेत्, स च भावः अत्र प्रकाशनीयः। अतः तदर्थं पुनरपि प्रार्थनां करोति। विश्वात्मानमनन्तं व्याकृतदेवादिविशिष्ट विविधभेदं तं कल्याणगुणनिकेतं कृष्णं वन्दे क्षराक्षरातीतं। पूर्वोक्तमेव तं कृष्णम् अहं वन्दे कर्षणगुणशीलम् आकर्षणगुणशीलं तं सहजानन्दं मम इष्टदेवं कृष्णस्वरूपं तं परमपुरुषं। कीदृशं तं? क्षराक्षरातीतं, सः अतीतः। क्षरस्वरूपं यद्वर्तते जगत् इदम् एकपाद्विभूतिरूपेण विद्यमानं, पुरतः अक्षिसाक्षिभूतम्। एवञ्च अक्षरं यत् अक्षिसाक्षिभूतं नास्ति, प्रमाणैः एव अवगन्तुं शक्यते। एतदपेक्षया त्रिगुणं तत् त्रिपाद्विभूतिः, तत्तादृशम् अक्षरं धाम। ताभ्याम् उभाभ्यामपि अयमतीतः, नाम प्रपञ्चात् सर्वथा अतीतः। क्षराक्षरातीतं तं कृष्णं अक्षरे धाम्नि विराजमानं परमपुरुषं मम इष्टदेवं सहजानन्दं। योऽयं पूर्वश्लोके प्रोक्तं खलु, योऽयम् अस्मिन् कलौ युगे अवततार। द्वापरे कृष्णः आसीत्, एवञ्च त्रेतायां
श्रीरामचन्द्रः आसीत् स एव इदानीमत्र मम इष्टदेवरूपेण श्रीस्वामिनारायणरूपेण अवततार तम् अहं क्षराक्षरातीतं भगवन्तं वन्दे वन्दनं करोमि। सः पुनः कीदृशः? कल्याणगुणनिकेतः। निकेतं नाम निःशेषेण स्थातुं शक्यरूपेण विद्यमानं स्थानं। निकेतनं नाम गृहम्। अयं परमात्मा परमपुरुषः गृहं भवति। कस्य गृहम्? आश्रयस्थानं। कस्य आश्रयस्थानं? गुणानाम् आश्रयस्थानं। सर्वेषां कल्याणगुणानाम् आश्रयस्थानं। अस्मास्वपि गुणाः भवन्ति, केचन गुणाः भवन्ति, एतस्मिन् केचन, एतस्मिन् केचन, तस्मिन् केचन। अन्यः कश्चित् सद्गुरुरूपेण वर्तते चेत् तस्मिन् किञ्चित् केचन बहवः, परन्तु सर्वेपि कल्याणगुणाः एकस्मिन्नेव स्थाने इति चेत् स च परमपुरुषः एव। अतः अयं समस्तकल्याणगुणाकरः। गुणानां निकेतनं, दोषाणां स्थानमपि न भवति सः। हेयप्रत्यनीकः, हेयप्रतिभटः। अकल्याणाः ये गुणाः वर्तन्ते, गुणाः इति न उच्यन्ते, अवगुणाः, दोषाः, तेषां तु प्रतिभटः। ते दोषाः, तन्मध्ये एकोऽपि दोषः तस्मिन् न भवति। तदेव परमपुरुषस्य चिह्नं। यथा शङ्खचक्रं भवति तथा सकलकल्याणगुणाकरत्वं हेयप्रत्यनीकत्वं तदेव परमपुरुषस्य चिह्नं तत्। तादृशः अयं चिह्नद्वयविशिष्टः समस्तकल्याणगुणाकरः हेयप्रतिभटः। तत्तादृशं तं परमपुरुषं येनं कृष्णम् अहं वन्दे प्रणमामि। पुनः कीदृशं तं वन्दे? सः स्वयम् अक्षरे धाम्नि नित्यरूपेण पूर्वोक्तक्रमेण नित्यमुक्तानुषक्तः, नित्यैः मुक्तैश्च सर्वैः सर्वदा सेव्यमानः अयं परमपुरुषः परमात्मा स्वयं बहु भूत्वा प्रपञ्चरूपेण अभवत्। अयं विश्वस्वरूपः। स्वां स्वकीयं देहमेव विस्तारमकरोत्। कथं? प्रतिज्ञां करोति। सदेव सौम्येदमग्र आसीत् एकमेवाद्वितीयं। स्वयमग्रे बहुस्यां प्रजायेयेति स ऐक्षत। सः परमात्मा इच्छामकरोत्, सङ्कल्पमकरोत्। संकल्पः इति चेत् तत्पूर्णं भवत्येव। इसलिए हमको भी यहाँ बड़े लोग सिखाते हैं ना, तमें पहला संकल्प करो थई जाए। संकल्प चेत विश्वासपूर्वक बुद्धि विशेषः भवत्येव इत्याकारक निर्णयः क्रियमाणे इच्छापूर्वक बुद्धि विशेषे पूर्वजानां सर्वेषाम् अनुग्रहो भवति। सः संकल्पः सत्संकल्पः एव भवति, अतः पूर्णतां गच्छति। एवं परमात्मा अस्माकं सर्वेषां कृते अनुग्रहः कार्यः इत्येवं रूपेण इति विचिन्त्य स्वामेव बहु कृत्वा विस्तारं कृत्वा प्रपञ्चरूपेण अभवत्। स्वस्य देहमेव व्याकृतमकरोत्। व्याकृत देह देवादि कथं व्याकृतमकरोत्, विस्तारमकरोत्? देवादिरूपेण, देवतिर्यं मनुष्य स्थावररूपेण। स्थावरः पर्वत, वृक्ष, पर्वत, महीधर, समुद्रादिरूपेण विस्तारः। इंद्रादिरूपेण, देवरूपेण विस्तारः। इंद्रः, चतुर्मुख ब्रह्मा, वरुणः, वायुः, कुबेरः एवं रूपेण विस्तारः। देवादिरूपेण, तिर्यग्रूपेण, प्राणिरूपेण, गोमहिषादिरूपेण, क्रूर प्राण्यादिरूपेण, सिंह तादृशादिरूपेण अपि स्वामेव बहु अकरोत्।
विस्तारमकरोत् यतोहि वयं सर्वेपि तस्य देहरूपेण विद्यमानाः तस्मिन् देहे एव परमपुरुषे एव वयं विशेषणरूपेण स्मः अस्मत्कृते पूर्वं रूपमपि नासीत् नामापि नासीत् सः यदा विस्तारमकरोत् तदानीं वयं मनुष्यरूपेण समागताः केचन साधुरूपेण केचन ब्राह्मणरूपेण केचन क्षत्रियरूपेण स्वस्वकर्मानुगुणरूपेण विस्तारं प्राप्ताः परमपुरुषः स्वस्य देहरूपेण विद्यमानानां समेषां सर्वेषां कृते एकं सदवकाशम् अयच्छत् चलो आप सब आगे बढ़ो मैं आपके साथ हूँ आप अकेले नहीं हैं अनेन जीवेन आत्मना अनुप्रविश्य नाम रूपे व्याकरवाणी हमको अकेले छोड़े नहीं हमारे सब में मैंने देव तिर्यंग मनुष्य स्थावरों में सब में इंद्रादिक में भी चतुर्मुख ब्रह्मादिक में भी हमारे में भी केवल ब्राह्मण में केवल क्षत्रिय में केवल ऐसा भी नहीं सब में प्राण्यादिषु पश्वादिषु मृगादिषु स्थावरादिषु गुल्मादिषु समुद्रादिषु नद्यादिषु सर्वत्र अपि मैं आपके साथ हूँ मैं आपके साथ आपके अंदर पहुंचूंगा तो ही आपको एक ऐसा शरीर आएगा उसका एक रूप आएगा उसका एक नाम आएगा दीक्षा ले लिए तो नहीं होगा भगवान का प्रवेश होने के बाद ही दीक्षा नाम मिलता है तादृश अनुप्रवेशार्थम आचार्यस्य संबंधः अपेक्षितः वही दीक्षा प्रक्रिया तादृश संबंधार्थम माता पितरोः संबंधः अपेक्षितः इसलिए उसमें नामकरण संस्कार गर्भाधानादि से शुरू करके पूरा संस्कार से होके एक बच्चा सिद्ध होता है एतत् सर्वं कथं सिद्धं भवति चेत् परमपुरुषस्य प्रवेशेन एकं मोबैल् सिद्धमभूत् चेत् तेन किमपि न भवति परमपुरुषस्य अन्तर्यामिरूपेण प्रवेशो भवति तदानीमेव एतस्य कृते एकं कम्पनी निश्चितं भवति तस्य एकं नाम सिद्धं भवति S24 ऐसा किमपि नाम वदन्ति खलु एवं रूपेण नाम रूपे व्याकरवाणी पुस्तकमपि एवं सिद्धं न भवति तस्य नामापि परमपुरुषस्य प्रवेशेनैव भवति अतः व्याकृत देवादि भेदं देव तिर्यंग मनुष्य स्थावरादि रूपेण स्वामेव यथा परमपुरुषः व्याकृतमकरोत् विस्तारमकरोत् तत्तादृशः अयं परमात्मा परमकृपालुः हमारा माता पिता भी हमको जन्म दे देते हैं हमारे साथ तो अंदर नहीं रह पाएंगे गुरु भी दीक्षा दे देते हैं नाम दे देते हैं मंत्र दे देते हैं काम तो हमको ही करना आगे हमको ही बढ़ना नहीं बढ़े तो हमको ही नीचे उतरना परंतु परमात्मा एवं नास्ति परम कृपालु उनका कृपा को कुछ भी सीमा ही नहीं है इतना कृपा है ये हमारा देह कितने भी दुर्गंध हो कैसे भी हो हमारा बुद्धि भी कितने भी कलुषित हो मन भी कितने भी खराब हो तो भी छोड़ते नहीं अंदर प्रवेश कर देते मुझे इनको अच्छा करना है कैसे भी करके ले जाना है उनका कर्म तो है ही परंतु छोड़ूंगा नहीं सहारा तादृशः कृपालुः परमात्मा अतः तादृशं तं परमात्मानं यदि वयं नुमः यदि वयं तच्छरणागताः भवामः तदानीमेव अस्माकं जीवनकाले विद्यमानाः सर्वेपि विघ्नाः निरवशेषेण विनष्टाः भवेयुः अतः प्रार्थना स्तोत्रं स्तुतिः मनसा शरणागतिः संकल्पः दंडवत् प्रणामः असकृत् प्रणामः प्रदक्षिणादिकं पूजादिकं नित्यपूजादिकं महापूजादिकं महापूजादिकं सर्वम् अनवरतं भवेत्
अनवरतं माने कण्टिन्यूस्लि सर्वदा अपेक्षितं। तदानीमेव तद्ध्यानपराः भवितुमर्हामः। तदानीमेव पदे पदे प्रत्येकस्मिन्नपि वस्तुनि अणु रेणु तृण काष्ठादिषु सर्वत्रापि भगवत्स्वरूपस्य दर्शनं, भगवदन्तर्यामिणः स्वरूपस्य दर्शनं वयं कर्तुं शक्नुमः। अतः तत्तादृशदृष्ट्या प्रार्थना विधेया, तत्तादृशी शिक्षा अस्मत्कृते भवेत्। अतः वारं वारं नौति तं परमात्मानं परमपुरुषं कीदृशं, यतोहि इयन्तः जीवाः, जीवानां संख्या कियदिति अपि वयं गणयितुमपि न शक्नुमः। अनन्तेषु जीवेषु देवतिर्यग्मनुष्यस्थावरादिषु अन्तर्यामिरूपेण परमात्मा भवेत् चेत् तस्य स्वरूपं कियत् स्यात्, अत्यन्तम् अनन्तं भवेत्। केवलम् अन्तर्यामिरूपेणापि नास्ति, सर्वत्र व्याप्य अपि वर्तते, परस्वरूपेणापि वर्तते। वारं वारं यदा कदाचित् शिष्याणां शिष्टानां शिक्षा, शिष्टानां रक्षणं, दुष्टानां शिक्षणं भवितव्यं, विभवरूपेण अवतारं करोति, रामरूपेण, कृष्णरूपेण, मत्स्यरूपेण, कूर्मरूपेण, वराहरूपेण, नरसिंहरूपेण। एतत् दश अवताराः, भगवतः अवतारास्तु असङ्ख्याकाः। यदा यदा यस्य यस्य यादृशं कष्टं समायाति तादृशस्य कष्टस्य परिहारार्थं सः परमपुरुषः स्वयं उर्व्याम् अवतीर्य परिहारं करोति। अतः तदीयं स्वरूपमपि अनन्तं, तस्य सर्वत्रापि आत्मरूपेण वर्तते। अतः सर्वमेव तस्य कृते स्थानम्, आश्रयस्थानम्। अतः सर्वस्यैव आत्मायं, कस्य, विश्वस्यैव, अण्डकोटिब्रह्माण्डस्यैव आत्मा विश्वात्मानम् अनन्तं क्षराक्षरातीतं तं परमपुरुषं कं कृष्णं कल्याणगुणनिकेतं, समस्तकल्याणानां गुणानाम् आश्रयस्थानं। समस्तकल्याणाः गुणाः एव वर्तन्ते इति चेत् दोषाः तु न स्युः एव। अतः हेयप्रतिभटः इत्यपि ज्ञायते एव। तादृशं तं परमपुरुषम् अहं वन्दे, प्रणमामि। ग्रन्थस्य आदौ प्रणमामि। अतः निर्विघ्नम् इदं ग्रन्थं समाप्तिम् इयात्। ग्रन्थस्य अध्ययनस्य आदौ अहं वन्दे, प्रणमामि। अतः मदीयम् अध्ययनमपि पूर्णतां गच्छेत्। सः योगिराट् गोपालानन्दमुनिः। अतः एकवारं प्रार्थनां करोति चेदपि तदीयः ग्रन्थः परिसमाप्तिं गच्छति। परन्तु वयम् एतादृशाः संसारिजनाः, अत्र विद्यमानाः, अस्माकं कृते तु विघ्नाः इतोप्यधिकाः, अनन्ताः। अतः वारं वारम् अस्माभिः प्रार्थनाविधेयः, प्रत्यहं प्रार्थनाविधेयः। तदानीमेव अस्माकम् अध्ययनं कदाचित् भगवदनुग्रहेण पूर्णतां गच्छति। अन्यथा सिलेबस पूरा हुआ ऐसा तो इतिहास ही नहीं है। सिलेबस उसको ही पूरा होता है जिसको अध्ययन में बीच में विघ्न नहीं होता है। एक को नहीं है तो भी हम सबको लाभ मिल जाता है अध्ययन का, परंतु जितना करे उतना है ना। प्रत्यहम् एतस्य प्रार्थनाश्लोकस्य पाठः विधेयः आदौ, तथा शीघ्रं कण्ठस्थमपि कुर्वन्तु। भावपूर्वं वयं भगवतः अनुध्यानं कुर्मः, तेन सुबोधिन्याः अध्ययनमपि पूर्णतां गच्छेत्। जय श्री स्वामिनारायण। विश्वात्मानमनन्तं व्याकृतदेवादिविधभेदं तं कल्याणगुणनिकेतं कृष्णं वन्दे क्षराक्षरातीतं। जय श्री स्वामिनारायण। जय श्री